गणराजस्तोत्रम् सुमुखो मुगबुक्मार्चितः सुखबुद्ध्यै निखिलार्तिशान्तये अखिलश्रुतिशीर्षवर्णितः सकलाद्यः सदास्तु मे ह्यदि प्रणवाकृतिमस्तके नयः प्रणवो वेदमुखावसानयोः अयमेव विभाति सुस्फुटं ह्यवतारः प्रथमः परस्य सः प्रथमं गुणनायको बभौ त्रिगुणानां सुनियन्त्रणाय यः जगदुद्भवपालनाद्य येष्वज विष्णवी स सुरप्रणोदकः विधिविष्णुहरेन्द्रदेवतादिगणानां परिपालनाद्विभुः अपि चेन्द्रियपुञ्जचालनाद्गणनाथः प्रतितोर्थः स्फुटम् अनिमामुखसिद्धिनायका भजत साधयदीष्टकामनाः अपवर्गमपि प्रबुद्ध्रियो निजदासस्य तमो विहत्य यः जननी जनकः सुखप्रदो निखिलानिष्टहरोऽखिलेष्टदः गणनायक एव मामवेद्रद पाशाङ्कुशमोदकान् ददत् शरणं करुणार्णवः समे शरणं रक्ततनुश्चतुर्भुजः शरणं भज कान्तरायः शरणं मङ्गलमूर्तिरस्तु मे सततं गणनायकं भजे नवनीतादिककोमलान्तरं भजनात् भवभीतिभञ्जनं स्मरणाद्विघ्न निवारणक्षणम् अरुणारुणवर्णराजितं तरुणादित्यसमप्रभं प्रभुं वरुणायुधमोदकावहं करुणामूर्तिमहं प्रणौमि तं क्वचनो मूषकवाहनं प्रभुं मृगये त्वज्ञतमोवनीतले विबुधास्तु पितामहादयस्त्रिषु लोकेष्वपि यं न लेभिरे शरणागतपालनोत्सुकं परमानन्दमजं गणेश्वरं वरदानपटुं कृपानिधिं हृदयाब्जे निददामि सर्वदा सुमुखे विमुखे सति प्रभौ न महेन्द्रादपि रक्षणं कदा त्वयि हस्तिमुखे प्रसन्नताभिमुखेनापि यमाद्भयं भवेत् सुतरां हि जडोऽपि पण्डितः खलु मूकोऽप्यति वाक्पतिर्भवेत् गणराजदयाद्रवीक्षणादपि चाज्ञः सकलज्ञातामियात् अमृतं तु विषं सुधा परमानस्तु नगोऽप्यनुः कुलिशं तु तृणं पविर्गणनाथाशु तवेक्षया भवेत् गतोऽसि विभो विहाय मां ननु सर्वज्ञ न वेत्सि मां कथं किमु पश्यसि विश्वदृड् न मां न दया किमपि ते दयानिधे अयि दीनदया सरित्पते मयि नैष्ठुर्यमिदं कुतः कृतं निजभक्तिसुधालवोऽपि यन्न हि दत्तो जनिमृत्युमोचकः नितरां विषयोपभोगतः चपितं त्वयारमूल्यमेनसा अहहाज्ञतमस्य साहसं सहनीयं कृपया त्वया विभो भगवन्नहितारकस्य तेवत मन्त्रस्य जपः कृपस्तथा न कदैकदियापि चिन्तनं तव मूर्तेस्तु मयाति पात्मना भजनं न कृतं समर्चनं तव नामस्मरणं न दर्शनं हवनं प्रियमोदकार्पणं नवदूर्वाण समर्पिता मया न च साधु समागमः कृतस्तव भक्ताश्च भयान सत्कृताः द्विजभोजनमप्यकरिणोवत दौराम्यमिदं क्षमस्व मे न विधिं तव सेवनस्य वा न च जाने स्तवनं मनुं तथा करयुग्मशिरः सुयोजनं तव भूयाद्रणनाथपूजनम् अत का गणनाथ मे गतिर्न हि जाने पतितस्य भाविनी इति ततनुं सदाव मामनुकम्पार्धकटाक्षवीक्षणैः इह दण्डधरस्य सङ्गमे खिल धैर्यच्यवने भयङ्करे अविधा गणराजको नु मां तनुपातावसरे त्वया विना वदकं भवतोऽन्यमिष्टादाक्षरणं यामि दया धनादृते अवनाय भवाग्निभर्जितो गतिहीनः सुकलेशवर्जितः श्रुतिमुग्यपतस्य चिन्तनं किमु वाचो विषस्य संस्थितं किमु पूजनप्यनाकृतेर समर्थो रचयामि देवते किमु मद्विकरास्त्वसेवनं किमु
रङ्कादुपचारवैभवं जडवामतितो निजस्तुतिं गणनाथेच्छसि वादयानिदे अधुनापि च किं दया न ते मम पापातिशयादिशीशेत् हृदये नवनीतकोमले न हि काठिन्यनिवेशसम्भवः व्यसनार्दितसेवकस्य मे प्रणतस्याशु गणेशपादयोः अभयप्रदहस्तपङ्कजं कृपया मूर्ध्नि कुरुष्व तावकं जननीतनयस्य दुःखपतं मुहुरेति प्रसवं दयार्द्रधीः मम दृग्विषयस्तथैव भो गणनाथाशु भवनुकम्पया गजराजमुखाय ते नमो मृगराजोत्तमवाहनाय ते द्विजराजकलाभृते नमो गणराजाय सदा नमोऽस्तु ते गणनाथ गणेश विघ्नराट् शिवसूनो जगदेकसुत्वरो सुरमानुषगीतमद्रशः प्रणतं मामव संसृतेर्भयां जय सिद्धिपते महामते जय बुद्धीश जनार्थ सद्गते जय योगी समूह सुद्गरो जय सेवारत कल्पनातरो तनुवाकृदयैरसच्च सद्यधन स्थात्रतये कृतं मया जगदीश करिष्यमाणमप्यखिलं कर्म गणेशतेऽर्पितम् इति कृष्णमुखोद्गतं स्तवं गणराजस्य पुरः पठेन्नरः सकलादिर्वर्जितो भवेत् सुत दारादिसुखी स मुक्तिभाक्।